नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि सरस्वती नमः सुभगामयस्कर तन्नो वातो मयो भुवातु भेषजम् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्जत्राः पुंसस्तानो भृजसे महि देवाहि तञ्जदायुः शिशुरे देवा अदितिः पञ्चजना अदितृजातमदितृजानितवम् शिशुरे देवाः शान्तिर्ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनुरघोरा पापकाशिनी तया सन्वासन्तमया गिरिशन्ताभिपाकशेः जामिगुं गिरिशन्तास्ते विदर्शिस्तवे शिवाङ्गिर्कृतां कुरुमारिको श्रीः पुरुषं जगता शिवेन पतसात्वा गिरिसाक्षात् वदाम यथा नः सर्वमि जगत् विजयस्य हेतुः जयेन्द्र पूज्यः जयस्य हेतुः विजयेन्द्र पूज्यः जयस्य विजयस्य च यन्निदानं विजयेन्द्र संतं हृदि भावयेऽहम्। अद्य अस्माकं सर्वेषां सुदिनं वर्तते यत् सर्वज्ञपीठाधीश्वराः श्री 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 कांची पीठाधिपाः जगद्गुरवः अस्माकं विश्वविद्यालयं प्रति समागताः इति अत्यन्तं सन्तोषः अनुभूयते यत् श्रीचरणाः पूर्वं भाष्यमण्टपस्य शिलान्यासार्थं समागताः आसन्। एवमेव बह्वीषु सभासु आरम्भार्थमपि समागताः अनुग्रहं च तैः कृतम् आसीत्। सप्तविध अनुपपत्ति विषये वाक्यार्थाः सञ्चालिताः आसन्। महतः प्रमोदस्य अयम् अवसरः शिवमन्दिरमत्र साक्षात् प्रकटितमासीत्। कारणं किमस्ति श्रीचरणानाम् अनुग्रह आशीर्वादबलेनैव। एते अत्र तिरुपतिनगरं प्रति यदा आगताः तदानीं सङ्कल्पः कृतः अस्माकं बालिकाः महिलाछात्रावासे ये सन्ति ते ताश्च अतीव भक्ताः भवन्ति। ते च प्रति सोमवासरं शिवध्यानं कृत्वैव भोजनं कुर्वन्ति। इतः गमनागमने कदाचित् क्लेशः भवति। सोमवासरे तत्र प्रदोषसमये गच्छन्ति चेत् पुनः आगमने विलम्बो भवति। तेन च महिलानां कदाचित् रक्षाविषये सन्देहो भवति चेत् विश्वविद्यालयस्य क्लेशः भवति इति छात्रावास अधिष्ठात्री अस्मान् सूचितवती एकं शिवमन्दिरम् अत्र भवतु इति। श्री गुरुभ्यो नमः। स्वामिपादान् प्रणम्य श्री कांचीपुर कामकोटि यतिराट् सिंहासनाध्यासितं श्री कांचीपुर कामकोटि यतिराट् सिंहासनाध्यासितं
కామాక్షి మృదుపాద పల్లవచలత్ పుంస్కోకిలం సద్గురుం కామాక్షి మృదుపాద పల్లవచలత్ పుంస్కోకిలం సద్గురుం వేదారణ్య నటన్మయూరమనఘం భద్రాభయార్చిః పదం భూమి సంచరదీశ్వరం విజయినం సేవామహే సంతతం. పూః కాంచీనైవ కిం చ శృతి నినద కళాభాసమానా విపంచీ పూః కాంచీనైవ కిం చ శృతి నినద కళాభాసమానా విపంచీ తత్రాస్తి హ్యంబికా సా నవమివ విదధానా ఆకృతి ద్వంద్వమార్యా ఏకత్ర స్థావరా స్త్రీ వపుషి భగవతి దేవతా ప్రాంగణేపి పుంవేషా జంగమా రాజతి యతి వపుషా స్పర్ధమానా శివేన భూతిం సంలిప్య దేహే పరివిలసతి కాషాయ వస్త్రచ్ఛలేన భూతిం సంలిప్య దేహే పరివిలసతి కాషాయ వస్త్రచ్ఛలేన శూలం దుష్ట ప్రభేదాకృతిమపి వహతే యోగదండచ్ఛలేన తార్తీయం లోచనం యో ధరతి నిటల సత్కుంకుమాంకచ్ఛలేన పాయాన్న శంకరోసౌ విజయ గురుయతీశాన రూపచ్ఛలేన నిలింప వ్యాహారం జగతి సహసాయోజ్య వచసా నిలింప వ్యాహారం జగతి సహసాయోజ్య వచసా త్రయీ ధర్మం కృత్వా ప్రచురమపి సంచార మహసా పరం తత్వం గీత్వా మహితహిత సంబోధ మనసా జయత్యార్యారూపః జయత్యార్యారూపః సగురు విజయేంద్రో యతివరః. రాష్ట్రీయ సంస్కృత పీఠం సంప్రాప్య రాష్ట్రీయ సంస్కృత పీఠం సంప్రాప్య నిజాంఘ్రికమలయుగరజసా పూతవతే సద్గురవే ప్రణతితీరర్పయేమ సాష్టాంగం. అందుకని ఇంత ఈయన చేతి వహిస్తున్నా. అందుకని ఈయన ద్వారా వహిస్తున్నా. చూడబడి పారు మాల పోవడం మరి పారు. వారాణసీనాథమనాథనాథం శ్రీ విశ్వనాథం శరణం ప్రపద్యే. శృతిస్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాద శంకరం లోకశంకరం. అపార కరుణా సింధుం జ్ఞానదం శాంతరూపిణం శ్రీ చంద్రశేఖర గురుం ప్రణమామి ముదాన్వహం. దేవే దేహే చ దేశే చ భక్త్యారోగ్య సుఖప్రదం బుధ పామర సేవ్యంతం శ్రీ జయేంద్రం నమామ్యహం. సదాశివ సమారంభాం శంకరాచార్య మధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరా. కేచన విషయాः పూర్వ ఆలోచితా అపి విలంబేనైవ కార్యరూపేణ ఆగచ్చంతి. కేచన విషయాः యాదృచ్ఛికరూపేణ ప్రారబ్ధా అపి సుగమతయా శీఘ్రం ఫలం దాస్యంతి. తథా ఈశ్వరేచ్ఛాపి భవితవ్యా మనుష్య ప్రయత్నోపి ఆవశ్యకः. దాంపత్య నిర్వహణార్థం సృష్టికర్త బ్రహ్మ చతుర్వదన అచతుర్వదనో బ్రహ్మ చతుర్వదన బ్రహ్మ చతుర్ముఖ బ్రహ్మ हेतु अतीव प्रयत्नं कुर्वन्ति. सृष्ट्यर्थं सामान्य प्रयत्नः क्रियते. तैः सृष्ट्यर्थं सामान्य प्रयत्नः. अनेककोटि ब्रह्माण्डजननी इत्युच्यते खलु. अनेककोटि ब्रह्माण्डनिर्माणार्थं श्रमः अतीव नास्ति ब्रह्मणः. चतुर्मुखब्रह्मणः अतीव श्रमः नास्ति. अयत्नेनैव सिद्ध्यन्ति इत्युच्यते खलु. उपासनायाम् अयत्नेनैव सिद्ध्यन्ति. तथा तैः क्रियते. विवाहविषये तु प्रयत्नः अपेक्षितः. ब्रह्मणः अपि प्रयत्नः अपेक्षितः. विशेषप्रयत्नः अपेक्षितः.
निशा शशांकं शिवया गिरीशं श्रिया हरिं योजयतः प्रतीतः विधेरपि स्वारसिकः प्रयासः परस्परं योग्य समागमाय। निशा शशांकं रात्र्या साकं चंद्रस्य, शिवया गिरीशं पार्वत्याः परमेश्वरेण साकं, श्रिया हरिं लक्ष्म्याः एवं वेङ्कटेश्वरस्य श्रिया योजयतः प्रतीतः एवं ज्ञायते। विधेरपि ब्रह्मणोपि प्रयासः स्वारसिकः प्रयासः नाम अनेक श्रमसाध्यः, अनेक आलोचना घटितः। एवं त्वरितगत्या गन्तव्यं वा विलम्बेन गन्तव्यं वा, एतैः सह सम्भाषणं कर्तव्यं वा न कर्तव्यं वा, कदा कर्तव्यं सम्भाषणं सर्वम् आलोच्य विषयेरपि स्वारसिकः प्रयासः, श्रमसाध्यः प्रयासः। किमर्थं? समागमाय। प्रथमं समागमनं तदर्थं प्रयासः। योग्यानां समागमः। एकः कुलपतिः एके वर्तन्ते चेत् कुलसचिवः आवश्यकः, अभियन्ता आवश्यकः, अनन्तरं दैवज्ञः आवश्यकः, सर्वं सुमुहूर्ते सर्वं कर्तव्यम् इत्यादि। तस्मात् तत्र परस्परयोग्यानां समागमे सत्येव एकः विवाहः सम्पत्स्यते, तथा एकः उत्सवः सम्पत्स्यते, एका प्रतिष्ठा सम्पत्स्यते। तत्र अनालोचितमपि अथवा झटिति आलोचितमपि एक आलोचितोपि एकः कार्यक्रमः सुसम्पन्नः अद्य। कथं? पञ्चाङ्गं दृष्ट्वा अनन्तरं सर्वान् समालोच्य इदा कर्तुं शक्यते वा, इदानीं कर्तुं शक्यते वा इत्यादि आलोचना, व्यवस्था इत्यादि विषये आलोचना तु भविष्यति। पूर्वेद्युः सायङ्काले प्रदोषसमये नृत्तावसाने नटराजराजः ननादढक्कां नवपञ्चवारम् इति पञ्चवारसमये पञ्चवादनसमये कृतं नवपञ्चवारं खलु, नाम घटिकाविषयः अन्यः, नूतन घण्टासमये तु पञ्चवारं पूर्वेद्यः पञ्चवादनसमये तथा प्रदोषसमये एवं शिवस्य विशेषपूजा अर्चना इत्यादि व्यवस्था कृता। अद्यापि एवम् उभयमपि सम्यगेव अस्ति इत्येव मन्ये। पूर्वेद्युः रात्रौ काञ्च्यां मैत्रे मुहूर्ते शशलाञ्छनेन योगं गता सूत्तरफल्गुनीषु दिवसे फल्गुनी उत्तर दिव्यमुहूर्ते शिवकाञ्च्यां विवाहः सम्पन्नः। तत्र द्रविडदेशेपि रात्रौ काञ्च्यां विवाहः क्रियते। तत्र अत्र यथा आन्ध्रदेशे क्रियते रात्रौ, तथा तत्रापि तत्रैव एवं क्रियते। सामान्यतः दिने क्रियते तत्र द्रविडदेशे। अम्बायाः विवाहस्तु रात्रौ बोट्टु इत्यादि सम्प्रदायरूपेण एके आन्ध्रदेशीयः वर्तन्ते, ते एव कन्या गृहस्य प्रतिनिधित्वेन मधुपर्कादिकं समर्प्य, आन्ध्रदेशे कोऽपि वर्तते तत्र ते कन्यापक्षतः ते आगमिष्यन्ति, रजतपात्रादिकं स्वीकृत्य आगमिष्यन्ति, कन्यापक्षतः ते उपविश्य कन्यादानादिकं तत्र चलति। एवं यादृच्छिकरूपेण सुमुहूर्ते एवं उच्यते खलु महाराष्ट्रदेशे सुमुहूर्ते सावधान इत्यादि उच्यते। तत्र सम्यगेव सम्पन्नं। तत्र तथा प्रदोषसमये पूजनम्। अद्य शुक्रवासरे उत्तरफल्गुनी क्षेत्रे शिवस्य विवाहदिने
परमेश्वरस्य परिणयदिने अद्य सम्पन्नमिति काञ्चीनिवासस्यापि कृष्णमूर्तिदम्पत्योः एवं फलं काञ्चीनिवासस्य फलम् एवं वर्तते काञ्चीसम्बन्धः। संस्कृतभाषायाः कृते गीर्वाणभाषायाः कृते अनेककार्यक्रमाः अत्र प्रचलन्ति। रेखाभिरास्ये गणनादिवास्य 32 दन्तमयीभिरन्तः 14-18 द्वेधापि सन्तीति शशंसवेधाः। तत्र 14 एवं 18 आहत्य 32 इति। अत्र तथा तत्र प्रतिदिनम् अत्र नूतन आलोचनद्वारा तत्र शास्त्राणां एवं भाष्याणां प्रचारः इति विविधभारती इति कथ्यते खलु। तत्र अत्र द्वैविध्यं नास्ति, वैविध्यमेव अत्र वर्तते। एवं सम्यक् रूपेण अत्र सर्वेपि सम्भूय भूपकुरुते जगतः परिपालनम् इति चण्डी स्तोत्रे वर्तते। तत् सम्भूय भूपकुरुते जगतः परिपालनम् इति सर्वेपि सम्भूय एवं कार्यं कुर्वन्ति। शास्त्रज्ञाः सर्वेपि अधिकारिणोपि तत्र साहाय्यविषये निर्वहणविषये अतीव सौलभ्येन साहाय्यं सर्वं कृत्वा वेङ्कटेश्वरक्षेत्रे एवं दक्षिणदेशे राष्ट्रीयस्तर विश्वविद्यालय गैर्वाणविश्वविद्यालयरूपेण सर्वेपि उत्कलीयाः उत्तरदेशस्थाः सर्वेपि अत्र आगत्य पठन्ति। नेशनल् रूपेण एवं प्रचाल्यमानमस्ति। मन्दिरे यथा रक्तश्वेतवर्ण अलङ्कारः क्रियते तथा तत्र वृक्षाणामपि सर्वं प्राकारे यथा मन्दिरे प्राकारे यथा क्रियते तथा एवं सहजरूपेण नाम निर्माणं कर्तव्यमिति एकं वर्तते। तत्र प्रकृत्या निर्मिते परिसरे सौधशिलाद्वारा निर्माणमिति एकः अंशः। प्रकृत्या निर्मिते पर्यावरणे तत्र नरः महान् महाराजा एकत्र गच्छति तत्र वाटिका सन्दर्शनार्थं। यदि राजा तु गच्छति तु उपचारादिकम् आवश्यकं। तत्र विश्रान्त्यर्थं वा अथवा सन्दर्शनार्थं गम्यते। तथापि यत्र राज्ञः समावेशः भवति औपचारिकमपि कर्तव्यं तत्र एवं वर्णयति कविः विलासवापी तटवीचिवादनात् पिकालिगीतेः शिखिलास्य लाघवात् वनेऽपि तौर्यत्रिकम् आराराधतं क्व भोगमाप्नोति न भाग्यभाग्यनः। तत्र विश्वनाथमन्दिरं यदा निर्मीयते तदा प्रकृत्या रमणीयतया एवं सुन्दरपर्यावरणमपि सुन्दरपर्यावरणं न भीमशङ्करे अथवा वने खलु तत्राग्निमाधाय समिद्धम् इति तत्र सुन्दररूपतया निर्मितं वर्तते। तत्र श्रीनिवासमन्दिरं सर्वं वर्तते। शिवः तपस्वी तत्राग्निमादाय समिद्धं स्वमेव मूर्त्यन्तरमष्टमूर्तिः स्वयं विधाता तपसः फलानां केनापि कामेन तपश्चचार। तत्र सुन्दरपर्यावरणे केदारनाथे काष्ठमण्डपे समुद्रतीरे तत्र शिवस्य आराधनास्थलं वर्तते। श्रीशैले अटव्यां वर्तते। तथा तत्र प्रकृतिपरिसरे सर्वं कृतं वर्तते। विश्वनाथस्य मन्दिरम् इदानीमेव कुम्भमेळा समारोहः आसीत् प्रयागक्षेत्रे। काश्यामपि बहवः जनाः आगत्य अभिषेकं कृतवन्तः। शिवस्य अभिषेकः विशेषः इति कृत्वा प्रथमम् अभिषेकं कृत्वा अनन्तरम् आरार्तिकं कृतं।
वर्तित्रयोपेतमखण्डदीत्या तमोहरं बाह्यम् अथान्तरञ्च साज्यं समस्तामरवर्गहृद्यं गृहाण मृत्युञ्जय वंशदीपम् इति आर्षवंशस्य विस्तारः आवश्यकः संख्यया तथा उपासनापद्धत्या एवं सम्पन्नरूपेण द्रव्यसम्पत्त्यापि वंशदीपस्य विस्तारः आवश्यकः। विश्वनाथक्षेत्रे चातुर्मास्य अधिकमासयुक्तचातुर्मास्य सन्दर्भे अनेके पण्डिताः तत्र आगताः। अनेकगोष्ठीः नाम सभाः समायोजिताः, पञ्चाङ्गसभा, अग्निहोत्रिणां सभा, शास्त्रविदुषां सभा इति अनेक विविध राज्यभक्तानां नाम पञ्जाबी बेङ्गाली इत्यादि सर्वेषामपि सभा तत्र समायोजिता विश्वनाथमन्दिरे। तत्रापि विश्वनाथमन्दिरे इदानीं विस्तारोऽपि कृतः, तत्र स्थलस्य विस्तारोऽपि कृतः। साक्षादेव गङ्गातः तत्र सन्दर्शनार्थम् अवकाशः इदानीं प्रदत्तः। मध्ये स्थगितमासीत्, विघ्नाः जाताः अथवा भवनानि आसन् तत्र भवनानि। तत्र विश्वगुणादर्श चम्पू ग्रन्थे वदन्ति तत्र कृशानुः विश्वावसुः इति संवत्सरस्य नाम विश्वावसुः। तत्र काशी सकाशी भवदिन्द्रगेह सौधाग्रभागा बहुसप्तिनागा इति सौधानां वर्णनं भवनानां वर्णनं तत्र क्रियते। तत्र पूर्वकाले एव तथा उत्तमश्रेणी भवनानि आसन्, तथैव वर्तन्ते ततः कालात् आरभ्य। तथापि तत्र सङ्कुचितमासीत्, तत्र सौकर्यादिकं नासीत्। यदा महात्मा गान्धी महाशयाः तत्र तत्र शताब्दी मध्ये 20 अथवा 30 वत्सरे यदा काशीं प्रति गताः तथा तैरुक्तमासीत् शुद्धिः सनातनधर्मे मुख्या वर्तते, स्थलं शुद्धतया वर्तितव्यं, सौकर्यादिकमपि आवश्यकम्, अस्माकं विश्वासस्य स्थानं वर्तते विश्वनाथमन्दिरं, तत्र सौकर्यादिकं कल्पनीयमिति ते चिन्तितवन्तः। स्वराज्यस्य प्राप्तेः 20 वर्षेभ्यः पूर्वं तस्य सङ्कल्पस्य वा तथाविध चिन्तनस्य वा साकारता इदानीं नरेन्द्रमहोदयस्य कार्यकाले एवं विश्वनाथमन्दिरस्य तत्र स्थलविस्तारः एवं कृतः। इतोपि तत्र विश्वनाथमन्दिरस्य गङ्गातटविषये शङ्कराचार्याः एवं कथयन्ति, गङ्गातीरमनुत्तमं हि सकलं तत्रापि काश्युत्तमा मणिकर्णिकोत्तमतमा यत्रेश्वरो मोक्षदः। मोक्षसाम्राज्य तत्र यथा ललितासहस्रनामस्तोत्रे कथ्यते राजपीठनिवेशितनिजाश्रिता इति, तथा यत्रेश्वरो मोक्षता मोक्षसाम्राज्यं परमेश्वरः ददाति। तथाविध विश्वनाथस्य नाम सर्वेषां कृते अनुग्रहः क्रियते, सर्वेषां कृते अवकाशः दीयते, सर्वेषां कृते नाम स्त्रीबालवृद्ध बुधपामर निर्विशेषम् आनन्दयन्तमखिलं प्रणमेम नित्यमिति श्रीचरणकञ्चिस्वामिनां श्रीचरणानां विषये तदा पंडितेन तथा एवं वर्णनं कृतं। स्त्रीबालवृद्ध बुधपामर निर्विशेषम् आनन्दयन्तमखिलं, तथा विश्वनाथस्य अनुग्रहः सर्वेषां कृते लभ्यते। तादृश अनुग्रहमूर्तेः मूर्तिस्थापनं, कारुण्यमूर्तेः मूर्तिस्थापनं तथा शिवपरिवारस्यापि आगामिकाले तत्र भैरवादि
भैरव अतिक्रूर महाकाय कल्पांत दहनोपमा भैरवाय नमस्तुभ्यं अनुज्ञां दातुमर्हसि इति सर्वेषामपि परिवारस्य भविष्यति। पूर्वेद्युः चन्नपुरी क्षेत्रे नगर्यां विस्तृत शास्त्रसभा पंडितप्रवराणां मणिद्राविडशास्त्रिणां षष्ट्योत्तरपूर्ति सन्दर्भे अत्रत्यैरेव सर्वं समालोच्य राङ्कवाल विशेष राङ्कवाल सहित सन्मानादिकं कृत्वा विशेषसन्मानादि कार्यक्रमे अत्रत्यैः धायगुडे गणपतिभट्टे सर्वैः तत्र सम्भूय तत्र 70 विदुषां शास्त्रार्थगोष्ठी सम्पन्ना इति संस्कृतभाषाविषये शास्त्रार्थविषयेपि इदानीम् अभिवृद्धिं पश्यामः। एतत्तु श्रीचरणानां यः आशयः सङ्कल्पः आशीर्वादश्च विद्यते तस्य परिणामविकासः विवर्तवादः परिणामवादः इति कथयन्ति खलु परिणामविकासः तथा एवं तत् सुन्दरं वर्तते तदर्थे तथा विदुषां पोषणं विद्यायाः रक्षणम् इति उभयमपि कर्तव्यमिति अस्माकम् अभिप्रायः वर्तते। विद्यायाः रक्षणं तदर्थमेव इदानीं तेनाली संस्कृतभाषा शास्त्रपोषकसभाद्वारा व्युत्पत्तिवादग्रन्थे समग्रपरीक्षा इति इदानीं तथा परिचयः कृतः। बच्चाझा इत्यादि येषां व्याख्यानसहितपरीक्षायाः परिचयः कृतः। तथा अमुद्रितानां ग्रन्थानां मुद्रणं प्रचारे ये ग्रन्थाः न सन्ति तेषां प्रचारः वाक्यार्थप्रचारः इति कृत्वा समग्र या उन्नतिः वर्तते तदर्थं प्रयासः कर्तव्यः इति तत्र अवधानविषये एकोनविंशतिवयस्कोपि तथा सम्येव कल्पना वर्तते। कल्पना या क्रियते तदर्थम् एक्स्पोषर् बहु स्तरेषु गत्वा द्रष्टव्यं तदैव कल्पना उदेति कल्पनारहिता इति कथ्यते। कल्पना नाम तत्र सादृश्यरहिता इत्यर्थः। तत्र विसीममहिमा कल्पनारहिता इत्यादि तत्र कल्पना कर्तुं युवकाले तथा अवकाशः अतीव नास्ति। तथापि शब्दानां कण्ठस्थीकरणं कर्तुं शक्यते अर्थप्रतिपादनमपि कदाचित् कर्तुं शक्यते। कल्पनां कर्तुं एवं सामर्थ्यं वर्तते। तस्य प्रोत्साहनमपि अत्रत्यैः कुलपतिवासैः सर्वैः अपि तत्र क्रियते। प्रोत्साहनं यदि युवकानां कृते प्रोत्साहनं क्रियते तदा तु कल्पनाद्वारा प्रकल्पाः प्रारभ्यन्ते। प्रथमं कल्पना तद् अब्दुल् कलाम् एतैः उक्तं प्रथमं स्वप्नः द्रष्टव्यः अनन्तरं साकारः भविष्यति। निराकारस्य अपि प्रथमं स्वप्नदर्शनम् आवश्यकम् अनन्तरं निराकारब्रह्मणः सन्दर्शनं भविष्यति। सन्दर्शनं नाम तत्र ज्ञानगोचरः भविष्यति। दृष्टिगोचरः अन्यः ज्ञानगोचरः भविष्यति इति तथा विश्वनाथस्य प्रकृतिरमणीय प्रकृत्या रक्तायाः तव सुदति दन्तच्छदरुचेः इति शङ्कराचार्याः वर्णन्ति। प्रकृत्या रक्तायाः इति प्रकृतिसौन्दर्यम् अस्मद्भारतीयसंस्कृति परम्परायां प्रकृत्या रमणीयस्थाने अत्रत्य प्रकृतीनां कृते भारतीयप्रकृतीनां कृते सात्विकप्रकृतिसम्पादनार्थं संस्कृतभाषायाः प्रचारः अतीव आवश्यकः। यदि भारतदेशः सुसमृद्धः भवति शान्तिसमृद्धम् अमृतम् इति शान्तिसमृद्धिः अमृतत्वं च यदा भवति तदा सर्वेषां कृते सौख्यं भविष्यति विश्वशान्तिर्भविष्यति। तदर्थं भारतीयजनानां
संस्कृतिपरत्वेनापि तत्र वृद्धिः आवश्यकी। इदानीम् उपकुलपति प्रवासयानां सकाशे एकस्मिन् विषये सूचना प्रदत्ता वर्तते। एतयोः आगामि गोदावरी पुष्करसन्दर्भमनुसृत्य विश्वविद्यालयद्वारा इदानीमेव प्रारभ्य महाराष्ट्र तेलङ्गाना आन्ध्रदेशे ये गोदावरी तीरस्थ क्षेत्राः सन्ति, गोदावरी माहात्म्यं वर्तते, तद्विषये धर्मप्रचारदृष्ट्या किं कर्तव्यं, पुस्तकाविष्करणसहितं किं कर्तव्यम् इति आलोच्य भवननिर्माणविषये, वीथिनिर्माणविषये, सौकर्यनिर्माणविषये सर्वकारपक्षतः भविष्यत्येव। संस्कृतिपरत्वेन यथा इदानीं यः अनुभवः अस्माभिः दृष्टः कुम्भमेला सन्दर्भे, अनुभवादिकं परिशील्य गोदावरी पुष्करसन्दर्भे किं कर्तव्यं, तत्र धर्मप्रचारविषये विशिष्य किं कर्तुं शक्यते इत्यत्र विषये अत्रत्य पण्डितैः सर्वैः समालोच्य रिसर्च् पेपर् किमपि कृत्वा सर्वकारार्थं प्रेषणीयं। तदपि किमपि संस्कृतसाहित्यपरत्वेन अथवा सङ्गोष्ठीः, सङ्गीतसङ्गोष्ठीर्वा अन्यत्र तिरुपतिदेवस्थानं सर्वकारेण साकं किमपि आलोच्य तत्र जनाः आगच्छन्ति। तत्र दृष्टाः प्रयागक्षेत्रे तत्र यथा पदयात्राविषये अस्माभिः उच्यते खलु, शङ्कराचार्यैः पदयात्रा कृता सर्वमिति। तत्र वृद्धापि सर्वेपि, महिलाः वृद्धाः सर्वेपि कष्टम् अविगणय्य तत्र पदयात्रया तत्र आगताः, प्रयागक्षेत्रं प्रति आगताः। तथा अत्रापि बहवः आगमिष्यन्ति। गोदावरी विमलतीर्थकृतावगाहाः लिङ्गेषु सैकतमयेषु शिवं विभाव्य इति कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति गोदावरीतीरे आगमिष्यन्ति। तस्मिन् सन्दर्भे तत्र षण्मतप्रचारस्यापि कथमिति तत्र पञ्चायतनविषये एवं श्रेष्ठ्यं वर्तते, सर्वेषाम् आदरः क्रियते। तत्र इष्टदेवतायाः आराधनं विशेषरूपेण क्रियते। तथा समस्तदेवतानामपि विशिष्य तीर्थदेवताः सन्ति, तेषां कृते तत्र पूजा सपर्या इत्यादिकं कथं कर्तव्यमिति लघुरूपेण तत्र सौलभ्येन सर्वेषामपि ईश्वरानुग्रहः यथा लब्धः भविष्यति, तदर्थम् अस्माभिः यथा रेशन् मध्ये तत्र तण्डुलादिकं दीयते, शर्करादिकं सर्वं दीयते, तैलादिकं दीयते, तथा प्रसादः उपासनामार्गश्च एतादृशसंस्थया कथं कर्तुं शक्यते, तदर्थं संस्कृतभाषाद्वारा संस्कृतेः निर्माणं कथं भविष्यति इत्यत्रापि विषये विश्वनाथानुग्रहेण सर्वम् अद्य उत्तरफल्गुनीनक्षत्रे सम्यगेव सम्पन्नं शुक्रवासरे। तथैव विश्वनाथानुग्रहेण अत्रत्य राष्ट्रीयसंस्कृतविश्वविद्यालयद्वारा संस्कृतविश्वविद्यालयद्वारा प्रजानां हितार्थं प्रजानामेव भूत्यर्थं सताभ्यो बलिमग्रहीत्। तथा प्रजानां भूत्यर्थं किं कर्तुं शक्यते इति तत्र शतकोटिरपि आवश्यकी पठनार्थम्। अत्र सञ्चालनार्थमपि शतकोटिः आवश्यकं नाम निधिसङ्ग्रहणमपि तदा दिल्लीं प्रति गत्वा ते आनयन्ति। अस्मात् कोटिश्च दश चाहरेति उक्तं तथा शतकोटिरपि तर्कशास्त्रे शतकोट्यादिकमपि आवश्यकं, क्रोडपत्रादिकं
आवश्यकं कोशपत्रमपि आवश्यकं तत्र उभयोपि सङ्ग्रहं कृत्वा सम्यगेव एतत् वेङ्कटेश्वरस्य कृपया अयं विश्वविद्यालयः उत्तरोत्तर अभिवृद्धिं प्राप्य अत्रत्य अधिकारिणाम् अत्रत्य विदुषाम् अत्रत्य छात्राणां सर्वेषामपि श्रेयः परम्पराः यथा वेङ्कटेश्वर अनुग्रहेण प्राप्यते तदर्थं प्रार्थना क्रियते। शङ्कर जय जय शङ्कर। దంపతి రండి బాగా చేస్తున్నారు. విశ్వనాథ స్వామి మన వాళ్ళందరూ చాలా కాశీవాసం ఇంకా ఉంటారు. కాశీ గుర్తు తర్వాత ఇదని మన శ్రీవారు శ్లోకం చదివారు కదా తను శ్రీ ఇత్యాది కామాక్షం వారు మన స్వామివారిని చూస్తుంది అది ఉంటుంది. यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः या देवी सर्वभूतेषु मातृरूपेण संस्थिता या देवी सर्वभूतेषु दयारूपेण संस्थिता या देवी सर्वभूतेषु निद्रारूपेण संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता इत्यादि वर्तते। तत्र मातृशक्तिविषये भारतीयपुराणेषु सम्यगेव सोत्कर्षेण बहु उक्तं वर्तते। तस्मात् परिवारस्य संरक्षणार्थं कुटुम्बस्य संरक्षणार्थं तत्र स्त्रीणां शक्तिमत्वम् आवश्यकं। स्त्रीणाम् अशिक्षितपटुत्वमिति यद्यपि वर्तते तथापि यदि प्रशिक्षणं विशेषरूपेण क्रियते तदा समाजस्य उद्धारः भविष्यति। तदर्थम् अत्र कञ्चिपीठद्वारा अत्र तिरुपतिक्षेत्रे सम्प्रदायपाठशाला इति वर्तते। तस्य प्रधानपोषकत्वेन तत्र संस्कृतविश्वविद्यालयस्य पक्षतः बहु क्रियते। तथैव आगामिकालेपि संस्कृतसम्प्रदायपाठशालायाः प्रधानसंरक्षकत्वेन तत्र विश्वविद्यालयस्य साहाय्यं क्रियमाणं वर्तते। सन्तोषः। तदर्थं स्त्रीणां विद्याप्रदानविषये संस्कारसहित सङ्गीतसहित विद्याप्रदानविषये विश्वविद्यालयपक्षतः आदरेण बहु कार्यजातं क्रियते। तथैव महान् सन्तोषः। तथैव आगामिकालेपि तथैव सहयोगः तत्र सहकारश्च नाम पार्वत्याः तत्र पूजास्थानं सहकारमूले सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते। तस्मात् याः कुटुम्बिन्यः तासां कृते सहकारप्रदानेन एवम् एते भाग्यं मन्यन्ते इति तदर्थत्याः मन्यन्ते। तथैव कृष्णमूर्तिमासैः सम्प्रदायपाठशालाविषये तथैव विजयवाटिकायामपि नूतनतया प्रारम्भः कृतः। सम्प्रदायपाठशाला प्रारब्धा वर्तते। तत्रापि आन्लैन् द्वारा किमपि तथा कर्तुं शक्यते। साक्षात् अत्र क्रियते। तथा महान् सन्तोषः। तथैव भारतीयसमाजे कुटुम्बस्य भद्रता सुरक्षा सुविद्या सौभाग्यञ्च देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं तथा सौभाग्यञ्च भविष्यति। तथैव शास्त्रगोष्ठीविषये अत्र खण्डनखण्डकाद्यग्रन्थे विस्तृतरूपेण तत्र शास्त्रगोष्ठी सम्पन्ना। इतः एव तत्र गुरुजावशास्त्रमपि तत्र आगताः। तस्य समायोजनमपि भट्टद्वारा गणपतिभट्टद्वारा कृष्णमूर्तिविषयाणां प्रोत्साहकरेण
కూర్చోండి సంతోషం. రక్తచందన వనిత అది రక్తచందనం.